तदंगम श्रीचूर्ण श्रीचंदन परिपालनं च यथाशक्ति श्रीपांचरात्रोक्त विधिना करिष्ये। तदंगत्वेन कलशस्थापनं ध्यानावाहनादि षोडशोपचार पूजा आराधनं च करिष्ये। शरीरशुद्ध्यर्थं अस्पृश्य स्पर्श निवृत्त्यर्थं स्थलग्रहलब्धं पंचगव्य प्रोक्षणं च करिष्ये। Swami Narayana, Swami Narayana, Swami
સ્વામિનારાયણ બોલો સ્વામિનારાયણ ભગવાનની જય. કેટલાક દર્શન આપણા જીવન માટે એક સંભાળના રૂપ હોય છે, અલભ્ય હોય છે, દુર્લભ હોય છે. જિંદગીમાં આવા દર્શન, આવા પવિત્ર સાધુ, આવા ભજનિક સંત, એની અંતિમ વિધિ અને એ દર્શન આવા વિદ્વત્વરી આચાર્ય શ્રી રામપ્રિયજી વિદ્વાનો એ સાઉથની વિધિ પ્રમાણે વિધિ વિધાન સાથે જ્યારે અહીંયા ભૂદેવો આપણને વિધિ કરાવી રહ્યા છે. ધામધામથી સંતો અહીંયા પધાર્યા છે. હરિયાણાથી પૂજ્ય ભક્તિજીવન સ્વામી, તેમજ રાજકોટ ગુરુકુલથી પૂજ્ય ભક્તિવલ્લભ સ્વામી, કૃષ્ણપ્રિય સ્વામી, છાણીથી શ્રીરંગ સ્વામી, પૂજ્ય ધર્મપ્રકાશ સ્વામી, પૂજ્ય પીસી સ્વામી, પ્રેમ સ્વરૂપ સ્વામી, નર્મદા प्रणवस्य परब्रह्मरुणे देवी गायत्री छतः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः भूर्भुवस्सुवः प्राणायामं कुर्यात्. ॐ भूः ॐ भुवः ॐ सुवः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम् त्रिवारोज्यो दीर्घसोमृतं ब्रह्मभूर्भुवस्सुवरोङ्करं प्रक्षाल्य सङ्कल्पं कुर्यात्. सप्तम्योत्तर अष्टम्यां शुभतिथौ वासरस्तु बृहस्पतिवासरयुक्तायां पुनर्वसु नक्षत्रयुक्तायां श्री सीतारामचन्द्रस्य जन्म नक्षत्रयुक्तायां श्री पुण्यनक्षत्र पुण्ययोग पुण्यकरण श्री विष्णु नक्षत्र विष्णुयोग विष्णुकरण एवं गुणविशेषण विशिष्टायाम् अस्यां शुभतिथौ पुण्यतिथौ श्री भगवदाज्ञा भगवत्कैङ्कर्यरूपं श्रीमन्नारायण प्रीत्यर्थम् इष्टदेवस्य भगवतः श्री स्वामिनारायणस्य प्रीत्यर्थम् अद्य अच्युतगोत्रोद्भवस्य अस्माकं पुरा स्वामिनां हरिस्वरूपदासस्य यथाशक्ति यथा मिलितद्रव्यैः ब्रह्ममेधविधिना संस्करिष्यामि. तदङ्गं श्रीचूर्ण श्रीचन्दन परिपालनं च यथाशक्ति श्रीपाञ्चरात्रोक्तविधिना करिष्ये. तदङ्गत्वेन कलशस्थापनं ध्यानावाहनादि षोडशोपचार पूजा आराधनं च करिष्ये. शरीरशुद्ध्यर्थम् अस्पृश्य स्पर्शनिवृत्त्यर्थं स्थलग्रहलब्धं पञ्चगव्य प्रोक्षणं च करिष्ये. तदङ्गं पञ्चगव्य स्थापनं च करिष्ये. आदौ पञ्चगव्य स्थापनं क्षीरे सोमाय नमः. सोमावाहयामि स्थापयामि पूजयामि. ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्. ॐ भूर्भुवस्सुवः. ॐ भूर्भुवस्सुवः. श्रीमन्नारायणं परवासुदेवं लक्ष्मीनारायणम् आवाहयामि स्थापयामि पूजयामि. भूर्भुवस्सुवरो. ॐ नमो भगवते वासुदेवाय. वासुदेवमावाहयामि स्थापयामि ॐ नमो पूजयामि. भगवते सङ्कर्षणाय नमः. यशसाज्वलन्तीं श्रियं लोके देवजष्टावतारा तां ब्रह्मिणीं शरणमहं प्रपद्ये. लक्ष्मीर्मे नश्यतां त्वां वृणे. आदित्यवर्णे तपसो जातो वनस्पतिस्तव वृक्षोत बिल्वः. तस्य फलानि तपसानुदन्तु मायान्तराजाश्च बाह्या लक्ष्मीः. उपैतु मां देवसगः कीर्तिश्च मणिना सह. प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे. च्युत्पिपासामलां ज्येष्ठामलक्ष्मीर्नाशयाम्यहम्. अभूतिमसवृद्धिं च सर्वान् निर्णत मे गृहात्. तन्धद्वाराङ्गुराधर्षामित्यपुष्टाङ्गरीषिणी. ईश्वरीकुं सर्वभूतानां तामिहोपह्वये श्रियम्. मनसः काममागोरिं वाचः सत्यमसीमहि. पशूनां रूपमन्नस्य मयि श्रीश्रयतान्यशः. कर्दमेन प्रजाभूता मय्ये. दैवी स्वस्तिरस्तु नः. स्वस्तिर्मानुषेभ्यः. ऊर्ध्वं दिगातु भेषजम्. शन्नो अस्तु द्विपदे. शञ्चतुष्पदे. ॐ शञ्चयोरवृणीमहे. गातुं यज्ञाय गातुं यज्ञपतये. दैवी स्वस्तिरस्तु नः. स्वस्तिर्मानुषेभ्यः. ऊर्ध्वं जिगातु भेषजम्. शन्नो अस्तु द्विपदे. शञ्चतुष्पदे. ॐ भूर्भुवस्सुवः.
શાલિગ્રામનું ॐ ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्वा अद्यतिष्ठद्दशाङ्गुलं पुरुषमेवेदं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वस्येषानः यदन्येनातिरोहति एतावानस्य महिमा अतोऽज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतं दिवि त्रिपादोऽध्व उदयः पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामत् शासनानशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चात् भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्व